तृतीयस्कन्धः अथ षड्विंशोऽध्यायः 26th chapter। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः ज्ञानं निःश्रेयसार्थाय पुरुषस्य आत्मदर्शनं यदाहुर्वर्णयेतत्ते हृदयग्रन्थिभेदनम् अनादिरात्मा पुरुषः निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिः विश्वं येन समन्वितं स एषः प्रकृतिं सूक्ष्मा देवीं गुणमयीं विभुः यदृच्छयैवोपगताम् अभ्यपद्यत लीलया गुणैर्विचित्रा सृजति स्वरूपा प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः सैह ज्ञानगुहया एवं पराभिध्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते तदस्य संश्रितिर्बन्धः पारतन्त्र्यं च तत्कृतं भवति अकर्तुरीशस्य साक्षिणो निर्वृतात्मनः कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम् देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम ब्रूहि कारणयोरस्य सदसच्च यदात्मकम् श्रीभगवानुवाच यत्तत्त्रिगुणमव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुः अविशेषं विशेषवत् पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिः दशभिस्तथा एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः महाभूतानि पञ्चैव भूरापो अग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे इन्द्रियाणि दशश्रोत्रं त्वदृग्रसननासिकाः वाक्करौ चरणौ मेढ्रं पायुर्दशम उच्यते मनोबुद्धिः अहङ्कारः चित्तमित्यन्तरात्मकं चतुर्धा लक्ष्यते भेदो वृत्त्यालक्षणरूपया एतावानेव सङ्ख्यातो ब्रह्मणः सगुणस्य सन्निवेशो मया प्रोक्तः यः कालः पञ्चविंशकः प्रभावं पौरुषं प्राहुः कालमेके यतो भयम् अहङ्कारविमूढस्य कर्तुः प्रकृतिमीयुषः प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टायतः स भगवान् काल इति उपलक्षितः अन्तःपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवान् आत्ममायया दैवाक्षुभितधर्मिण्यां स्वस्यां योनौ परः पुमान् आदत्तवीर्यं सासूत सह तत्त्वं हिरण्मयं विश्वम् आत्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः स्वतेजसा पिबत्तीव्रम् आत्मप्रस्वापनं तमः यत्तत्सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकं स्वच्छत्वम् अविकारित्वं शान्तत्वम् इति चेतसः वृत्तिभिर्लक्षणं प्रोक्तं यथापा प्रकृतिः परा महत्तत्त्वाद्विकुर्वाणात् भगवद्वीर्यसम्भवात्
क्रियाशक्तिः अहङ्कारः त्रिविधः समपद्यत वैकारिकस्तैजसश्च तामसश्च यतो भवः मनसः च इन्द्रियाणां च भूतानां महतामपि सहस्रशिरसं साक्षात् यमनन्तं प्रचक्षते संकर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयं कर्तृत्वं करणत्वं च कार्यत्वं च इति लक्षणं शान्तघोरविमूढत्वम् इति वा स्यादहङ्कृतेः वैकारिकादिकुल्बानात् मनस्तत्त्वमजायत यत्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः यद्विदुर्यनिरुद्धाख्यं हृषिकानामधीश्वरं शारदेन्दीवरश्यामं सम्राध्यं योगिभिः शनैः तैजसा तु विकुल्बानात् बुद्धितत्त्वम् अभूत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणामनुग्रहः संशयोऽथ विपर्यासो निश्चयस्मृतिरेव च स्वाप इति उच्यते बुद्धेः लक्षणं वृत्तितः पृथक् तैजसानीन्द्रियाण्येव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्तिः बुद्धेर्विज्ञानशक्तिता तामसा च विकुल्बानात् भगवद्वीर्यचोदितात् शब्दमात्रम् अभूतस्मात् नभस्रोत्रं तु शब्दगम् अर्थाश्रयत्वं शब्दस्य द्रष्टुः लिङ्गत्वमेव च तन्मात्रत्वं च नभसः लक्षणं कवयो विदुः भूतानां छिद्रदातृत्वं बहिरन्तरमेव च प्राणेन्द्रियात्मदिष्ण्यत्वं नभसो वृत्तिलक्षणं नभसः शब्दतन्मात्रात् कालगत्या विकुल्बतः स्पर्शो भवत्ततो वायुः त्वक्स्पर्शस्य च संग्रहः मृदुत्वं कठिनत्वं च शैत्यमुष्णत्वमेव च एतत् स्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्वतः चालनं व्यूहनं प्राप्तिः नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणाम् आत्मत्वं वायो कर्माभिलक्षणं वायोश्च स्पर्शतन्मात्रात् रूपं दैवेरितादभूत समुत्थितं ततस्तेजः चक्षुरूपोपलम्भनं द्रव्याकृतित्वं गुणता व्यक्तिसंस्थात्वमेव च तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः द्योतनं पचनं पानम् अदनं हिममर्दनम् तेजसो वृत्तयस्त्वेताः शोषणं क्षुद्रिडेव च रूपमात्राद् विकुल्बानात् तेजसो दैवचोदितात् रसमात्रम् अभूतस्मात् अम्भोजिह्वारसग्रहः कषायो मधुरस्तिक्तः कटु अम्ल इति नैकधा भौतिकानाविकारेण रस एको विभिद्यते क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विबाः रसमात्राद् विकुल्बानात् अम्भसो दैवचोदितात् गन्धमात्रम् अभूतस्मात् पृथ्वीघ्राणस्तु गन्धगः करम्बपूतिसौरभ्य शान्त उग्र अम्लादिभिः पृथक् द्रव्यावयववैषम्यात् गन्ध एको विभिद्यते भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तिलक्षणं नभो गुणविशेषोऽर्थो यस्य तत् श्रोत्रमुच्यते
वायोर्गुणविशेषोऽर्थः यस्य तत्स्पर्शनं विदुः तेजो गुणविशेषोऽर्थः यस्य तच्चक्षुरुच्यते अम्भो गुणविशेषोऽर्थः यस्य तद्रसनं विदुः भूमेर्गुणविशेषोऽर्थः यस्य स घ्राण उच्यते परस्य दृश्यते धर्मः अपरस्मिन् समन्वयात् अतो विशेषो भावानां भूमौ एव उपलक्ष्यते एतानि असंहत्य यदा महदादीनि सप्त वै कालकर्मगुणोपेतः जगदादिरुपाविशत् ततस्तेन अनुविन्देभ्यो युक्तेभ्योऽण्डम् अचेतनम् उत्थितं पुरुषो यस्मात् उदतिष्ठदसौ विराट् एतदण्डं विशेषाख्यं कमविद्दैः दशोत्तरैः तोयादिभिः परिवृतं प्रधानेन आवृतैर्बहिः यत्र लोकवितानोऽयं रूपं भगवतो हरेः हिरण्मयादण्डकोशात् उत्थाय सलिलेशयात् तम् आविश्य महादेवः बहुधा निर्बिभेदकं निरभिद्यतास्य प्रथमं मुखं वाणी ततोऽभवत् वाण्यावन्निरतो नासे प्राणोतो घ्राणयेतयोः प्राणाद्वायुरभिद्येताम् अक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यभिद्येताम् कर्णो श्रोत्रं ततो दिशः निर्बिभेदविराजस्त्व ग्रोमश्मस्वादयस्ततः तत ओषधयश्चासन् शिष्णं निर्बिभिदे ततः रेतस्तस्मादाप आसन् निरभिद्यत वै गुदम् गुदादपानोपाना च मृत्युः लोकभयङ्करः हस्तौ च निरभिद्येतां बलं ताभ्यां ततस्वराट् पादौ च निरभिद्येतां गतिस्ताभ्यां ततो हरिः नाढ्योऽस्य निरभिद्यन्त ताभ्यो लोहितमावृतं नद्यस्ततः समभवत् उदरं निरभिद्यत क्षुत्पिपासे ततस्यातां समुद्रस्तु एतयोरभूत् अथास्य हृदयं भिन्नं हृदयान्मन उत्थितं मनसश्चन्द्रमा जातः बुद्धिः बुद्धेर्गिरां पतिः अहङ्कारस्ततो रुद्रः चित्तं चैत्यस्ततोऽभवत् एते हि अभ्युत्थिता देवा नैवास्योत्थापने शकन् पुनराविविशुक्खानि तमुत्थापयितुं क्रमात् वह्निर्वाचा मुखं भेजे नोदतिष्ठ तदा विराट् घ्राणेन नासिके वायुः नोदतिष्ठत्तदा विराट् अक्षिणी चक्षुषादित्यो नोदतिष्ठत्तदा विराट् श्रोत्रेण कर्णौ च दिशः नोदतिष्ठत्तदा विराट् त्वचं रोमभिरोषध्यो नोदतिष्ठत्तदा विराट् रेतसा शिष्णमापस्तु नोदतिष्ठत्तदा विराट् गुदं मृत्युरपानेन नोदतिष्ठत्तदा विराट् हस्तौ इन्द्रो बलेनैव नोदतिष्ठत्तदा विराट् विष्णुः गत्यैव चरणौ नोदतिष्ठत्तदा विराट् नाडीर्नद्यो लोहितेन नोदतिष्ठत्तदा विराट् श्रुतृभ्यामुदरं सिन्धुः नोदतिष्ठत्तदा विराट् हृदयं मनसा चन्द्रः नोदतिष्ठत्तदा विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्तदा विराट् रुद्रोऽभिमत्या हृदयं नोदतिष्ठत्तदा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्राविशद्यदा विराट् तदैव पुरुषः सलिलादुदतिष्ठत्
यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोधियः प्रभवन्ति विनायेन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्य आत्मनि चिन्तयेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेये तत्त्वसमाम्नाये षड्विंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।